ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री हनुमते नमः। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शमेन तस्मै श्री गुरुवे नमः। श्री गजेंद्रकृत भगवान का स्तवन गजेंद्र मोक्ष। श्री सुखवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेंद्रवाचो ओम नमो भगवते तस्मै यते तच्चिदात्मकं पुरुषायाधिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं यायदं स्वयं योऽस्मात् परमः परस्माच्च परस्तं प्रपद्ये स्वयं भुवं या स्वात्मनीदं निजमाययार्पितं क्वचित् विभातं क्वचित् तत्तिरोहितम् अविद्यदृक्साक्षुभयं तदीक्षते सात्मभूलो बतु मां परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद गहनं गभीरं यस्तस्य पारे विराजिते विभु न यस्य देवा ऋषयः पदं विदु जन्तुः पुनः को रहति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तिसङ्गा मुनिः सुसाधवः चरन्त्यलोकव्रतं वृणं वने भूतात्मभूता सुहृता समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदोषे वा तथापि लोकाप्यसम्भवाय स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो ग्राम विदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय निष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मृडाय गुणधर्मणे निर्विशेखाय शाम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषाय आत्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्यय हेतवे तत्राश्चाय योक्ताय सुधाभासाय ते नमः। नमो नमस्ते अखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोऽपि वर्गाय परायणाय गुणारणच्छन्न चिदूष्ममपाय तच्छोभविस्फूर्जितमानसाय नैष्कर्मभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादृक्सम्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय श्वांसेन सर्वतनु बृहन्मनसि प्रतितत् प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्ते ग्रहवित्तजने सुशक्तै दुष्प्रापणाय गुणसंगविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्ति इष्टां गतिमाप्नुवन्ति किं त्वासिखोरात्यपि देहाभ्यं करोतु भेदभ्यदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्तो आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्मविभाति दूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचरा नाम रूप विभेदेन फलभ्या च कलया कृतः यथार्चिको अग्ने सवितुर्गर्भस्थयो नयान्ति संयान्तसकृत स्वरोचिका तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतर्यं न स्त्री न खण्डो न पुमान् न जन्तुः नायं गुणः कर्म न सन्त चासन्
निखेद शेखो जयताद शेखो जिजीविखे ना है मिहा मुआ की मंतवश्चावृत भयोन्या इच्छामि कालेन न यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्ववेदिशं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्मणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं असह्यवेगो शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्य वर्त्मने नायं वेदशुमात्मानं यत्शक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुकवाचो एवं गजेन्द्र उपवर्णयत् निर्विशेखं ब्रह्मादयो विविधलिङ्गभेदाभिमानः नैते यदोपसहस्रपुनर्खिलात्मकत्वात् तत्राखिलमर्मयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्यद्विजैः सह संस्तुबुद्भिः छन्दोमयेन गरुणेन समुह्यमानं चक्रायुधोभ्यं गमदास्यतो गजेन्द्रः स्वन्तः सरस्योरुबलेन गृहीतो आर्तो दृष्ट्वा गरुत्मतिहरिं उपात्य चक्रम् उच्छिप्य शाम्बुजकरं गिरिमाह कृच्छ्रा नारायणाखिल गुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसा व्यतीर्यो सग्राह्यमाशु सरसः कृपयोज्जहारो ग्राहादिपाटितमुखादरणिना गजेन्द्रं सम्पश्यतां हरिरमोच दुस्त्रियाणाम्। अथ श्री परमात्मने नमः। विष्णु सहस्रनाम स्तोत्रम्। ओम यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे वै सम्पायनुवाचो श्रुत्वा धर्मानुशेखेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषितो युधिष्ठिरवाचो किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मर्चन्तः प्राप्नुयुर्मानवः शुभं को धर्मः सर्वधर्माणां भवता परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात्। भीष्मवाचो जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः ततस्ततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमभ्यं ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एकमेव सर्वधर्माणां धर्माधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चयन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो अव्यापिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् प्रलयं यान्ति पुनरेव युगच्छये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिर्गीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभूतप्रभुः भूतकृतभूतभृतभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यापुरुषः साक्षी क्षेत्रज्ञोऽक्षरो च योगो योगविदं एतः प्रधानपुरुषेश्वरः नरसिंहवपुः केशवः पुरुषोत्तमः सर्वः शिवः स्थाणुर्भूतादिनिधिरव्ययः
स्तंभो भावनो भर्ता प्रभवा प्रभुरीश्वरा स्वयंभू शंभुआदित्य पुष्कराक्षो महाश्वन अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशा पद्मनाभो मरप्रभु विश्वकर्मा मनुस्त्वष्टा स्तविष्ठा स्तवरो ध्रुवा अग्राह्या शाश्वता कृष्णो लोहिताक्षा प्रतार्दनः प्रभूतस्त्रिकोब्धाम पवित्रं मंगलम परम ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापति ऋणगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेशा शरणं शर्म सुरेता प्रजा भवा संवत्सरो व्यालः प्रत्यः सर्वदर्शनः अजः सर्वेश्वरः सिद्धा सिद्धि सर्वाधियच्युतः वृखा कपीरमे आत्मा सर्वे योग विनश्रिता वसुर्वसुर्वसुमनः समसत्या समात्मा समिता समः अमोघा पुण्डरीकाक्षो विकर्मा विकाकृति रुद्रो बहुशिरा बभ्रुर्विष्णोनिः सुचप्सर्वाः अमृता शाश्वता स्थाणुर्बरारोहो महातपः सर्वगा सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेद व्यंगो वेदांगो वेद कविः लोकाध्यक्षा सुराध्यक्षो धर्माध्यक्षा कृता कृतः चतुरात्मा चतुर्भुः चतुर्दष्ट चतुर्भुजा राजस्वभूषणं भोक्ता सहस्रजगदादिजा अनुगो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रो वामनः प्रांसुरमोघः शुचिरुजितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सायोगी वीरः माधवो बन्धु अतीन्द्रियो महामायो महोत्साहो महाबला महाबुद्धिर्महावैर्यो महाशक्तिर्महादितिः अनर्देशवपु श्रीमान् प्रमेयात्मा महाद्रिधको महेश्वासो महीभर्ता श्रीनिवासास्तां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दम्नो हंसा सुपर्णो भुजगोत्तमो हिरण्यनाभा सुतपः पद्मनाभा प्रजापतिः अमृत्युः सर्वदिक्सिंहः सन्धाता सन्धिमान्नित्रा अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धामो सत्या सत्यपराक्रमा निमिषो अनिमिषः सर्वी वाचस्पतिरुदारधि अग्रणीर्ग्रामणिः श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृतात्मा संवृता संप्रवर्धनः संवर्तको अनिलो बड़धरणीधरा सुप्रसादः प्रसन्नात्मा दिग्विश्व विभुः शतकर्ता सत्कृता साधुर्जनो नारायणो नरः असंख्येयो प्रमेय आत्मा विशिष्टा सृष्टिकृत शुचि शुद्धार्था शुद्धसंकल्पा सिद्धिदा सिद्धिसाधना वृखा हि वृखभो विष्णुर्वृखपर्वा वृखोदरा वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः शुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः सुपिविष्टः प्रकाशनः ओजस्तेजो द्युतिधरा प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मंतश्चंदांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु सस्बिन्दु सुरेश्वरो औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतवत् भवन्नाथ पवनः पावनो पावनोऽनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगाधिकतियुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्थो सहस्रजितन्तजितो इष्टो विशिष्टा श्रेष्ठेष्टा खण्डो नहुसो वृखा क्रोधयः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युता प्रथिता प्राणः प्राणदो वाशवानुजा अपां निधिरधिष्ठानं प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वर्धो वायुवाहिनः वासुदेवो बृहद्भानुवादिदेवः पुरन्दरः अशोकस्तारणस्तारासूरः सौरीजनेश्वरः अनुकूलः सतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षो पद्मगर्भः शरीरभृतो महर्धिर्वृद्धो वृद्धात्मा महाक्षो गणध्वजः
अतुलः सर्वो भीमा समयज्ञो हविर्हरि सविलक्षणलक्षण्यो लक्ष्मी भानुसमतिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवानमिताशिनः उद्भवाच्छोभणो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः प्रर्धि परम स्पष्टस्तुष्टा पुष्टा सुवेक्षणा रामो ब्राह्मो बिरजो मार्गो नयो नयो नयः वीरा शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठा पुरुषा प्राणा प्राणदा प्रणवा पृथु रणगर्भा शत्रुघ्नो जिव्याप्तो वायुरधोक्षजो ऋतुसुदर्शनः कालः परमेष्ठी परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारा प्रस्तावरास्ताणु प्रीमाणं बीजमभ्यम अर्थोनर्थो महाकोशो महाभोगो महाधन अनिर्विण्णः स्विष्टो भूर्धर्मय यूपो महामखः नक्षत्र नक्षत्री क्षमा क्षमा समीहना यज्ञो महेज्यश्च क्रतुः सत्रं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रता सुमुखा सूक्ष्मा सुकोशा सुखदा स्वहत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी विनैकात्मा नैकर्मकृतो वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः सर्वे गुण धर्मकृत धर्मी शतशतक्षरमक्षरम् अभिज्ञाता सहस्रांशु विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्था सिंहो भूतमहेश्वरा आदिदेवो महादेवो देवेशो देवभृद्गुरु पुत्रो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपा सोमा पुरोजित पुरुषोत्तमः विनियोज्यः सत्यसन्धोदाचार्यः सत्त्वास्तुतां पतिः जीवो बनेताल साक्षी मुकुंदो अमित विक्रमः अम्बो निधिरन्तात्मा महोदधिशयो अन्तकः अजो महार्यः स्वाभाव्योजिता मित्रः प्रमोदिनः आनंदो नंदनो बन्धः सत्यधर्मः त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदास्त्रेदशाध्यक्षो महाभृङ्गशृङ्गः कथान्तकृतो महावराहो गोविन्दः सुखेन कनकाङ्गुदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदा स्वाङ्गोजितः कृष्णो दुःखः सङ्कर्षोच्युतः वर्णो वार्णो वक्षा पुष्कराक्षो महामनः भगवान् भगयानन्दी वन्माली हरायुधो आदित्यो ज्योतिरादित्य सहिष्णु गतिशतमः सुधर्मा खण्डपारसूर्दारुणो दिवणप्रदः दिवस्प्रके सर्वदृग्व्यासो वाचस्पतिर्योनिजः त्रिशामाशामगः सामनिर्वाणं भेकजं विशगो संन्यासकिच्छमा शान्तो निष्ठा शान्तिपरायणं स्वाङ्गा शान्तिदा सृष्टा कुमुदा कुलेशतो गोहितो गोपतिर्गोप्ता बकवाक्षो भुजबकप्रिया अनिर्वर्ती निवृत्तात्मा संक्षिप्ता श्रीमकृच्छवा श्रीवत्वक्षा श्रीवासा श्रीवती श्रीमतांबरो श्रीदा श्रीसः श्रीनिवासः श्रीनिधि श्रीभावना श्रीधरा श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छा स्वङ्गास्तानन्दो नन्दी ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशया उदीर्णः सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोका शोकनाशनः अर्चिष्मानर्चिता कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथा प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः सौरिः सूर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशपरविष्णु वीरो अनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मः महातेजः महोरगः महाकृतुर्य महायज्वा महायज्ञो महादितिः सभ्या सप्रिया स्तोत्रं स्तुतिः श्रोतारमणप्रियः
पूर्णः पूरयता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदा वसुप्रदो वासुदेवो वसुर्वसुमनाभि सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुनिलयो अनलः दर्पया दर्पतो दृप्तो दुर्धरो अतः पराजितो विश्वमूर्तिर्महामूर्तिर्दीप्तिमूर्तिर्मूर्तिमान् अनेकमूर्ति अव्यक्ता सत्मूर्तिः स्वताननः एको नैकः सवाहकः किं यत्तत् पदम् अनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णे वर्णो हेमांगो वरांगश्चंदनांगदी वीरिः विषया शून्यो घृताशीरश्चलाचलः चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृको सुमेधा मेधजो धन्या सत्यमेधा धराधरा तेजो वृको द्युतिधरा सर्वशस्त्रवृतांबरो प्रग्रह्यो निग्रहो व्याघ्रो नैकशृंगो गदाग्रजः सर्वमूर्तिश्चतुर्बाहुः चतुर्व्यूहः चतुर्यतिः चतुरात्मा चतुर्बाहो भावो चतुर्वेद विदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्गावासो दुरार्यः शुभांगो लोकसारंगः सुतन्तस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरः सुंदो रत्नाभा सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिंदु अक्षोभ्यः सर्वभागी सुरेश्वरः महाहृदो महागर्तो महाभूतो ओम महाभूतो महानिधि कुमुदा कुंदरः कुंदः पर्जन्यः पावनो अनिलः अमृताशु अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभा सुवृता सिद्धा शत्रुजित शत्रुतापनः निग्रोधो दुम्बरो अश्वत्थचाणूरान्ध्रनिकूदिनः सहस्रार्ची सप्तजहुवा सप्तैधा सप्तवाहनः अमूर्तिरनुगो चिन्त्यो भयकतभवनाशनः अणुर्बृहत्कृतः स्थूलो गुणगुणमहान् ओम अधृता स्वधृता स्वास्यः राघवंशो वंशवर्धनः भारभृत कथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः ओम धनुर्धरो धनुर्वेदो दंडो दमयिता दमः अपराजिता सर्वसहो नियंताय नियमो यमः शत्वान् सात्विकः सत्यः सत्यधर्मप्रायणः अभिप्रायः प्रियारोहः प्रियकृतप्रीतिवर्धनः विहाय सगतर्ज्योतिः सुरुचिर्हुतभुग्भुः रविर्विरोचनः सूर्यः सवितार्विलोचनः अनंतो हतभुग्भोक्ता सुखदो नैकगोजोग्रजः अनिर्विण्णः सामर्षि लोकाधिष्ठान्मद्भुतो सनातन तमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिमुख स्वस्ति दक्षिणो रौद्रः कुंडली चक्री विक्रम्यूर्जित शासनः सप्तातिगः शब्दशः शिश्रः सर्वरीकरः अक्रूरापयशलो दक्षो दक्षिणः क्षमणाम्बरो विद्वत्तमो बीतभया पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो स्वस्वप्ननाशनो वीर्यः रक्षणायन् संतो जीविनः पर्यवस्थितो अनन्तरूपो अनन्तश्रीर्जितवन्युर्भयाभयः चतुरस्थो गवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्वो लक्ष्मी सुवीरो रुचिरांगदो जननो जन जन्मादिर्भीमो भीम विपराक्रमः आधारनलियो दाता पुष्पहासः प्रजागरः ऊर्ध्वगा सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीविनः तत्त्वं तत्त्वदेकात्मा जन्ममृत्युजरातिगः भूर्वः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहिनः दक्ष भृद यज्ञकृत यज्ञी यज्ञभुग यज्ञसाधनः यज्ञान्तकृत यदनुग्रह्यम् अनन्तामन्नादियोचाम् आत्मयोनिः स्वयं जातो वैखानः साम गायनः
देवकी नंदना सृष्टा क्षितीशा पापनाशना शंखभृन्नंदन की चक्री सांगधर्मा गदाधरा रथांगपाणि अक्षोभ्य सर्वप्रहरणायुध ओम नमः। इदं कीर्तनीय केशवश्महात्मना नाम सहस्रम दिव्यानां शेखेण प्रकीर्तितं या इदं शृणुयात् नित्यं याश्चापि कविकीर्तयेत् न शुभं प्राप्नुयात् किंचित् स्वमुत्रे च मानवो। वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् प्रिययो ज्ञानसमृद्धः या शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान् यः सदोत्थाय शुचिस्तथगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यसा प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्वी विन्दति भवत्यरोगो धृतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येतापन्नः दुर्गाण्यति तरत्यसु पुरुषः पुरुषोत्तमो स्तुवन्नाम सहस्रेण भक्तिमन्वितः वासुदेवाश्रयो मर्त्यो कवासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम न वासुदेव भक्तानाम अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते। एवं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुख शांति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभे न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे देहु स चन्द्रार्कनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विद्यतानि महात्मना सर्वासुरासुरगन्धर्वो स यक्षोरगराक्षसं जगद्वसे कीर्तेदं कृष्णस्य सचराचरम् इंद्रियाणि मनोबुद्धिस्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञो च सर्वागमानामाचारः प्रथमं परिकल्पते आचार प्रभो धर्मो धर्मस्य प्रभुरक्षितो ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं वेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सौख्यं विद्या स्वल्पादिकर्म च वेदाः सहस्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूताननेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभोग्यः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेत् य इच्छेत् पुरतः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवां पेयं यान्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ओम तत्सदिति महाभारते सहस्रम महानुशासन के प्रवणि भीष्मदृष्ट संवादे श्री विष्णुर्दिव्य सहस्रनाम स्तोत्राय नमः।